ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्रुं पुरुषानहम्। ॐ जातवेदसे सुनवामसो ममराति यतो निदहाति वेदः सनः पर्षदति दुर्गाणि विश्वानावेव सिन्धुन्दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीघुं शरणमहं प्रपद्ये। सुतरसितरसे नमः। अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथिवी बहुला न उर्वी भव शोकायतनयाय शम्योः विश्वानि नो दुर्गः जातवेदः सिन्धुन्ननावादुरितातिवर्षे कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गि प्रचोदयात्। महाशक्त्यै नमः। आनन्दकर्पूरनीराजनं दर्शयामि।